हरये नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकम् 23 चित्रकेतु चरितम् प्राचेदसस्तु भगवन् न परोहि दक्षः त्वत्सेवनं व्यथितसर्गविवृद्धि कामः आविर्बभूवि तथालसदष्टबाहुः तस्मै वरं ददिततां च वधूम सिग्नी तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा धवमार्गमाबुः नैकत्रवासं ऋषये समुमोच शापं भक्तोदमस्तुवऋषिरनुग्रहमेव मेने षष्ठ्या तदो दुहितृविसृजदः कुलौघान् दौहित्रसूनुरदतस्य स विश्वरूपः त्वस्तोत्रवर्मितमजाभयन् इन्द्रमाजौ देवद्वतीयमहिमा खलु सर्वजैत्रः प्राक्सूरसेनविषये किल चित्रकेतुः पुत्राग्रहीर्पतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमदतत्र हते सपत्नी सङ्कैरमुह्यतवशस्तव माययासौ तं नारदस्तु सममङ्किरसादयालुः सम्प्राप्य धावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिराविमोहं त्यक्त्वा ददर्शनभितौ नृपतिं न्ययुक्त स्तोत्रं च मन्त्रमपि नारददोथ लब्ध्वा दोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाभ्यकुण्ठमधिरन्भजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण भक्तनुदिसिद्धघनावृतेन प्रादुर्भवन्नचिरतोऽनुदिभिः प्रसन्नः तत्त्वात्मतत्त्वम् अनुगृह्य धिरो ददात त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं दवशुन्तरीभिः सङ्गादिरेगरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाभ्यमगः समाजे निःशङ्गमङ्गहृतवल्लभम् अङ्गजारिं निःशङ्गमङ्गहृतवल्लभम् अङ्गजारिं तं शङ्करं परिहसन् उमयाभिसेभे निःसम्भ्रमस्त्वयम् अयाचितशापमोक्षः वृद्रासुरध्वम् उपगम्य सुरेन्द्र योधी भक्त्यात्मतत्त्वगदनैः समरे विचित्रं शत्रोरभिप्रमभभास्य गतः पदं ते शत्रोरभिप्रमभभास्य गतः पदं ते त्वत्सेवनेन तिथिरिन्द्रवदोत्यदापि तान् प्रत्युदेन्द्र सुहृतो मरुदोऽपि लेपे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वम् अवमां भवनालयेश हरये नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द